हरिः ओम्। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्ते। गुरुब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधा सहायमतिसुन्दरमन्दहासं वातालये समरिसं हृदि भावयामि। ॐ श्री परमात्मने नमः। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ अथ श्रीमन्नारायणीयं प्रथमं दशकं श्री भगवन्महिमानुवर्णनं सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमसतसहस्रेण निर्भास्यमानम् अस्पष्टुं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तद्धावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम्। एवं दुर्लभ्य वस्तुन्यपि सुलभतया अस्तलब्धे यदन्यत् तन्या वाचा धिया वा भवति बत जनः क्षुद्रतैवं स्फुटेयम्। एते तावद्वयन्तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः। सत्तैयत्तत्पराभ्याम् अपरिकलनतो निर्मलन्तेन तावत् भूतैर्भूतैन्द्रियैस्ते यैस्ते वपुरिति बहु श्रूयते व्यासवाक्यम्। तत्सत्यत्वात् यदच्चादितपरसुख तत्सच्चाद्यदच्चादितपरसुखस्थितिगर्भनिर्भासरूपम् तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निर्वीणानेकमुक्तावळि सुभगतमे निर्मल ब्रह्म सिन्धौ कल्लोलोलालसु कल्लोलोलासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा तस्मान्नो निष्कलस्त्वं सकलेति वचस्त कलास्वेन भूमन् निर्व्यापारोऽपि निष्कारणमजभजसे यत्क्रियामीक्षणाख्यां तेनैवो देवित्येति तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले तस्या संशुद्धमंसं कमपि तमतिरोधायकं सत्त्वरूपं सत्त्वं धृत्ता ददासि स्वमहिमहिमा विभवा कुण्ठवैकुण्ठरूपं तत्ते प्रत्यद्धारा धरललितकला यावलीकेलिकारं लावण्यासैकसारं सुकृतिजनदृशां पुण्यपुण्यावतारम् लक्ष्मी निस्सङ्कलीला निलयनममृत शब्दसन्दोहमन्तः सञ्चिन्तकानां वपुरनकलये सञ्चिन्तकानां वपुरनकलये मारुतागारनाथ कष्टाते सृष्टिचेष्टा बहुतर भव खेदावहा जीवभाजाम् इत्येवं पूर्वमालोचितमजितमया नैव मध्याभिजाने नोचीजा नोचेज्जीवा कथं वा मधुरतरमिदं तत्त्वपुष्यत्र सार्धं श्रोत्रै नेत्रै श्रोत्रैश्चपीत्वा परमा रससुधाम्बोधिषु पूरे रमेरन् नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितानभ्यर्थान् कामानजस्रम् इति रतिर्परमानन्दसान्द्राङ्गतिं च
इत्तन्निःशेषलभ्यो निरवधिकफलं पारिजातो हरे त्वं क्षुद्रं तं शुक्रवाटी मबलशति यद्धमर्धिव्रजोऽयम् कारुण्यात् काममन्यं ददति खलु परे सात्वदस्तं विशेषात् ऐश्वर्याधीशतेऽन्ये जगति परजने सात्वनोऽपि स्वरस्त्वं तैयुच्चैरारमन्ति प्रतिपदमधुरे चेतनास्फीतभाग्याः त्वञ्चात्मा रामये वेच्चतुलगणगणासारधूरे नमस्ते ऐश्वर्यं शङ्करादीश्वर विनयमनं विश्वतेजो हराणां तेजस्संहारि वीर्यं विमलमपि यशो निःस्पृहैच्छोपगीतम् अङ्गासङ्गा सदा श्रीरखिल वदसि न क्वापि ते सङ्गवार्ता तत्त्वाताकारवासिन्मुनहर भवच्छब्दमुख्याश्रयोऽसि इति श्रीमन्नारायणीये भगवद्महिमानुवर्णनं नाम प्रथमं दशकं समाप्तम् नारायणाखिल गुरु भगवन् नमस्ते नारायणाखिल गुरु भगवन् नमस्ते अथ द्वितीयं दशकं सूर्यस्पर्धिकिरीटमूर्धतिलकप्रोद्भासि पालान्तरम् कारुण्याकुलनेत्रमात्रहसितोल्लासं सुनासापुटम् गण्डोद्यन्म परावकुण्डलयुगं कण्ठोज्ज्वलत्कौस्तुभम् तद्रूपं वनमाल्यहारपटलश्रीवत्सदीप्तं भजे केयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयाङ्कित श्रीमद्बाहुचतुष्कसङ्कदगदा सङ्कारि पङ्केरुहाम् काञ्चन काञ्चन काञ्चनाञ्चितलसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजित्युतिपदां मूर्तिं तव चिच्चिदम् यत्रै लोक्यमहीयसोऽपि सम्मोहनं मोहनात् कान्तं कान्तनिदानतोऽपि मधुरं माधुर्यदुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं तद्रूपमाश्चर्यतोऽप्याश्चर्यं भुवनेन कस्य कुतुकम् कृष्णाति विष्णो विभो तत्तातृङ्गदुरात्मकं तव वपुः सम्प्राप्य सम्पन्नैः सा देवी परमोत्सुका चिरतरं नास्ये भवत्वक्तेष्वपि तेनास्वापत्तकष्टमच्युत विभो तद्रूपमानोज्ञकप्रेमस्थैर्यमयाद च मयाद च चापलबलाबत चापल्यवार्तोदभूत् लक्ष्मी सावकरामणीय कौरुत कृतैवेयं पयेसस्थिरे तस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते एतद्वागणगुणानुकीर्तनरसासक्ता हि भक्ता जनाः तेषेषावशिष्य स्थिरैव प्रस्तावदत्तादरा एवं भूतमनोज्ञतान वसुधा निश्चन्दसन्दोहनम् तद्रूपं परिचिद्रसायनमयं चेतोहरं शृण्वताम् सद्य प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकम् यासिञ्चत्यपि शीतबाष्पविसरैरानन्दमुच्चोद्भवैः एवं भूततया हि भक्तिविहितो योगस्य योगत्वया तु कर्मज्ञानमया ददृशोत्तमतरो योगीश्वरै गृह्यते सौन्दर्ये करसात्मिके तयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निश्रममेव विश्वपुरुषैर्लब्धा रमालवल्लभा भक्तिर्निश्रममेव विश्वपुरुषैर्लभ्या रमावल्लभा निष्कामं नियतस्य धर्मचरणं यत्कर्मयोगाभिधं तद्दूरेत्य फलं यदो विषये
उपनिषदज्ञानोपलभ्य पुनः तत्तय्यक्ततया सुदुर्गमतरम् चित्तस्य तस्माद्विभो तत्त्वेमात्मक भक्तिरेव सततं स्वादीयसी श्रेयसी। अध्यायासकराणि कर्मपटलानि आचर्य निर्यन्मला बोधे भक्तिपदे तवापुचितता मायान्ति किं तावता निष्ठा तर्कपदे परं तव वपुर् ब्रह्माख्यमन्ये पुनः चित्तार्थत्वमे त्वमे तमृत चित्तार्थं त्वमृतेर्वचिन्त्यन् बहुभिः सिद्धन्ति जन्मान्तरैः तद्भक्तिस्तु कदा रसामृतझरी निर्मज्ञनेन स्वयं सिद्धन्ति विमलप्रबोधपदवीमक्लेशसत्सन्वती सद्यसिद्धिकरीत्ययत्यै विभो सैवास्तु मे तत्पदप्रेम प्रौढिरसाध्रता द्रुततरं वातालयातीश्वर इति श्रीमन्नारायणीये भगवद्रूपवर्णनं नाम द्वितीयदशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ तृतीयं दशकम् पठन्तो नामानि प्रथमभरसिन्धो निपतिताः स्मरन्तो रूपं ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्ताः स्वयि खलु रमन्ते परममून् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् गदकृष्टं कष्टं तव चरणसेवारसभरेऽप्यनासक्तं चित्तं भवति बत विष्णो गुरुदयाम् भवत्पादाम्बोजस्मरणरसिको नाम निभान् अहं कायं कुहचन विवक्ष्यामि विजने कृपा ते जाता चेत् किमव नहि लभ्यन्तनुभृताम् मदीय क्लेशौघप्रशमनदशा नाम कियती न के लोकेऽस्मिन् निशमयि शोकाभिरहिता भगवद्भक्ता मुक्ता सुखगति समसक्ता विदधते मुनिप्रौढारूढा जगति खलु गूढात्मगतयः भवत्पादाम्बोजस्मरणविरजो नारदमुखाः चरन्ति सत्सैन्यं सततपरिनिर्भातपरचित् सदानन्दाद्वैतप्रसरमरिमग्ना किमपरं भवद्भक्तिस्फीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौघं न खलु हृदि सन्देहकणिका सचे नचेद्वासक्तोस्तव च वचनं सैनैगमवचः भवेन्नित्यारद्या पुरुषवचनप्रायमखिलं भवद्भक्तिस्तावत् प्रमुखमधुरा तत्पुनरसातु किमस्यारूढा चेत किल परितापप्रशमनी पुनः सान्ते स्वान्ते विमल परिबोधोदय मिलन महानंदाद्वैतं दसति किमतः पूर्णार्धमपरं वदूय क्लेशान् मे कुरु वचन युग्मं द्रुतरसं भवत् क्षेत्र प्राप्तौ कर्म विचते पूजन विधौ वन्मूर्त्यालोके नयन मदते पाद तुलसी परिघ्राणे घ्राणं श्रवणमपि ते चारुचरिते प्रबुधातिव्याधिप्रसवचरिते नाम मामकहृदि तदीयं तद्रूपं परमसुखचिद्रूपमुदीयात् यदा विस्मर्यासुं दुरुपशमपीडा परिभवान् मधुर्गेहादि सत्त्वय खलु पराञ्चोऽपि सुखिनः भवद्भक्ते सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूद्वरदगतपारं श्रममयन् भवद्भक्तोस्तं झटति कुरु मां कंसदमनः विमुक्ते भूयो विस्तविः करुणा यावदुदीयातु अहं तावद्देव प्रहित विविधार्थ प्रलपितः पुरक्लप्ते पादे वरद तव नेष्यामि दिवसान् यथा शक्यं व्यक्तिं नतिनुदिनि सेवा विरचयन्
इति श्रीमन्नारायणीये भक्त स्वरूप वर्णनम भक्ति प्रार्थना चेति तृतीयं दशकं समाप्तम्। नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते। अतः श्रीमन्नारायणीयं चतुर्थं दशकम् अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं च कल्यतां मम पुरुष तावतीं कल्यते भवदुपासनय्यया तस्तमष्टविधयोगचर्यया पुष्टया तु तत् तुष्टिमाप्नुयाम्। ब्रह्मचर्य दृढतादिभिर्यमैराप्लवादिनियमैश्च पाविताः कुर्महे दृढ मम ममे सुखासनं पङ्कजाद्यमपि वा भवत्पराः तारमन्तरनुचिन्त सन्ततं प्राणवायुमभियम्य निर्मला इन्द्रियाणि विषयादतापवृत्तास्महे भवतु पासनोन्मुखाः अस्फुटे वपुषिते प्रयत्रतः धारयेम दिशनां मुहुर्मुहुः तेन भक्तिरसमन्तरार्धताम् उद्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरं तत्स्वपुःसुचिरशीलनावसातु आश्रमं मनसि चिन्तयामहे निरतास्त्वदाश्रयाः जायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरता हृतात्मनां सान्द्रमोदरसमरूपमान्तरं ब्रह्मरूपमयतेव भासते तत्समादधनरूपिणीं स्थितिं तत्त्वसमा तत्समादधन तत्समाधनरूपिणीं स्थितुं तत्समास्वधनरूपिणीं स्थितुं तत्समाधिमयि विश्वनायका आश्रिता पुनरतः परिच्युतौ आरभे महि च धारणादिकम् चित्तमभ्यसन निर्भलोलसत्पुत् तत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलम् कुलमौलिताङ्गताः सञ्चरेम सुखनारदादिवत् तत्समाधिविजयेतु यः पुनः मन्त्रुमोक्षरसिकक्रमेण वा योगवत्समनिलं षडाश्रयैरुन्नयत्यज सुषुम्नयासनैः लिङ्गदेहमपि संत्यसञ्जन्नतः लीयते त्वयि परे निराग्रहः भूतलोककुतुकीतुमूर्ततः सार्धमेव करुणैर्निरीयते अग्निवासलवरक्षपक्षकै उत्तरायणजुषा च दैवतैः प्रापितो रविपदं भवत्परः मोदवान् ध्रुवतु पदान्तमीयते अस्तितोदमहरालये यदा शेषभक्तदहनोष्वनाद्यते ईयते भवदुपाश्रयस्तदा वेदसपदमतैः पुरैव वा तत्र वा तव पदे तवा वसन् प्राकृतप्रलययेति मुक्तताम् स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा तस्य चक्षितिपयो महो निलद्यो महत्प्रकृतिसप्तकावृतिः तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतं विभो अच्छिरादिगतिमीदृशीं व्रजन् विच्युतिर्न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयान् उच्चरन्तमनिलेश पाहि माम् इति श्रीमन्नारायणीये अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं चेति चतुर्थं दशकं समाप्तं नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते। अतः पंचमं दशकम् व्यक्ताव्यक्तमिदन्न किञ्चित् भवत् प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायालयम् नो मृत्युश्च सदामृतं च समपूर्णान्होनरात्रे स्थितिः तस्यैकस्यमशिष्यदाखिल परानन्दप्रकाशात्मना
कालं कर्मगणाश्च जीवनिवः विश्वं च कार्यं विभोः चिल्लीलारतिमेयुषित्वतयि तदा निर्लीनतामाययुः तेषां नैव वदन्त सत्यमयि भो सत्यात्मना तिष्ठतां नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवं च त्रिपुरार्धकालविगता वीक्षांसि सृष्टात्मिकां बिभ्राणे त्वयि चुक्षुभे त्रिभुवने भावाय माया स्वयं भूमायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान्विका सविदुस्तस्सा सहायक्रियाम् माया सन्निहितो वपुषा साक्षीति गीतो भवान् वेदेस्तां प्रतिबिम्बतो विवश्यवान् नेनै जीवोऽपि नैवापरः कालादिप्रतिबोधितादभवता संचोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजद्योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महन् तत्त्वं प्रधानस्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित्यो इत्युद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहं तत्त्वं महान् कल्वसौ सम्पुष्टं त्रिगुणैस्तमोति बहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमात् त्रिविधतामासाद्य वैकारिकः भूयश्चैजसतामसाविति भवन्नाद्येन सत्त्वात्मना निदेवानिन्द्रियमानिनो कृतदिशा वातार्कपार्श्यस्विनः महेन्द्राच्युतमित्रकान् विदुविधि श्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृत्त्यन्वितं तच्चान्तं करणं विभो तव बलात् सत्त्वां सवेदा सृजत् जातस्तैजसतो दशेन्द्रियगणस्तत्तामसात् पुनः तन्मात्रं नभसो मरुत्पुरपते शब्दो जनित्वत्तद्बलात् शब्दाद्योम ततः ससर्जित विभो सर्पं ततो मारुतं तस्माद्रूपमतो महोदचरसं तोयं च गन्धं महीम् एवं माधो पूर्वपूर्वकलना दाध्याध्यधर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्तदेन्द्रियगणा देवाश्च जातः पृथक् मोषे कुर्वनाण्डनिर्मितविधौ देवैरमीभिस्तदा त्वं नानाविधसुप्तभिन्नुतगुणस्तत्त्वान्वमून्याविशन् चेष्टाशक्तिमुदीर्य तानि घटयन् हैरण्यमण्डं यथा अण्डं तत्खलु पूर्वसृष्टिकसलिले तिष्ठत्सहस्रं समाः निबृन्दन कृताश्चतुर्दश जगद्रूपं विराडाह्वयम् रूपं निर्बिन्दन कृता चतुर्दश जगद्रूपौ विराडाह्वयम् साहस्रैकरपादमूर्तनिवहैर्निःशेष जीवात्मकः निर्पातोऽसि मरुत्पुरादिपसमां त्रायस्य सर्वामयात् इति श्रीमन्नारायणीये विराट् पुरुषोत्पत्तिवर्णनं नाम पंचमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ षष्ठं श्रीमन्नारायणीयं षष्ठं दशकम् एवं चतुर्दश जगन्मनतां गतस्य पातालमीशतव पादतलौ वदन्ति पादोद्धते समपि देवरसातलन्ते गुल्बद्वयं खलु महाफलमद्भुतात्मन् जङ्गे तलातलमधोसुतलं च जानु किञ्चोरुभागयुगलं वितलातले द्वे शोणीतलं जगन्नमम्बरमङ्गनाभिः वक्षस्य चक्रनिलयस्तव चक्रपाणे दिवामहस्तव मुखं च जनस्तपस्तु पालं शिरस्तव समस्तमयस्य सत्यम् निबद्ध वपुषे भगवन्नमस्ते
तद्ब्रह्मरन्ध्र पदमीश्वर विश्वकन्द चन्दासि केशो गणास्तव केशपासाः उल्लासिचिल्लयुगलं द्रुहिणस्य गेहं पक्ष्मा पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निःशेष निःशेष विश्वरचना च कटाक्ष मोक्षः कर्णो दिशो स्वीयुगलं तव नासिके द्वे लोभद्रपे च भगवन्नगरोस्तरोष्टौ तारागणस्य दशना शमनस्य दंश्रा माया विलास हसितं ससितं समीरः जिह्वा जलौ वचनमे सकुन्त पंक्तिः सिद्धादयः स्वगणा स्वरगणा मुखरन्ध्रमग्निः देवाभुजां स्तवन युगं तव युगं तव धर्मदेवः पृष्टं त्वधर्म ह्यदेव मनस्सुतांसुः अव्यक्तमे हृदयाम्बुजमम्बुजाक्षा कुक्षित समुद्र निवहा वसनन्तु नन्दे शेष प्रजापतिरसो वृषणो च मित्रः शोणीस्थलं मृगगणास् पदयोर्निकास्ते हस्तुष्टसन्दवमुखा गमनन्तु कालः विप्रादिवर्ण भवनौ वदनाब्जबाहुः बाहुचारूरुयुग्मचरणं करुणाम्बुदेते संसारचक्रमैकर चक्रधर क्रियास्ते वीर्यं महासुर गणोऽस्ति कुलानि शैलाः नाट्यसरिसमुदयस्तरवत्सरोमा जीवं जियादिदौ वपुरनिर्वचनीयमीसा ईदृग् जगन्मय वपुस्तव कर्म भाजां कर्मावसान समये स्मरणीयमाहुः तस्यां धरात्र वक्षे विमलात्मनेते पातालयादिव नमोऽस्तु निरुन्धिरोगान् इति श्रीमन्नारायणीये विराटे हस्य जगदात्मत्ववर्णनं नाम षष्ठं दशकं समाप्तं नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ सप्तमं दशकं हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठ दर्शनं च एवं देव चतुर्दशात्मक जगद्रूपेण जातः पुनः तस्योर्धं खलु सत्यलोकनिलये जातोऽसि दाता स्वयं यं संसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकं यो भूतरजो विकार विकसन्नानासि सृक्षारसः तोयं विश्वविसर्गदत्तहृदयं सम्पश्यमानः स्वयं बोधं कल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्तिवान् तावत् तावत् तावत्त्वं जगतां पते तपतपेत्येवं हि वैहायसीं पाणिमेन मशिष्यश्रुतिसुखां कुर्वं सत् प्रेरणाम् कोसो मामवदत् पुमानिति जलापूर्णे जगन्मण्डले दिक्षु दिग्वीक्ष किमप्यनिश्चितवता वाक्यार्थमुत्पश्यता दीयं वर्षसहस्रमात तपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वसलयं वैकुण्ठमेकाद्भुतं माया यत्र कदापि नो विकृते भाते जगद्भो बहिः शोकक्रोध विमोह साध्य समुखा भावास्तु दूरं गताः सान्द्रानन्तझरी च यत्र परमज्योतिप्रकाशात्मके तत्ते धाम विभावतौ विजयते वैकुण्ठरूपं विभो यस्मिन् नाम चतुर्भुजा हरिमणि श्यामावदातात्वितः दातात्विषः
नानाभूषणरत्नदीपितदशो राजद्विमानालयाः भक्तिप्रात तथा विनोत्ततपदा दिव्यन्ति दिव्या जनाः तत्ते दामनिरस्त सर्वसमलं वैकुण्ठरूपं जयेतु नाना दिव्यवधूजनैरभिवृता विद्युल्लता तुल्यया विश्वोन्माद विश्वोन्मादनहृतगात्रलतया विज्योतिता सान्तरा तत्पादाम्बुज सौरभैककुतुका लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीय दिव्यविभवं तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपते रत्नासनाध्यासितं बसत्कोटिलसत्किरीटकटकाद्या कल्पति प्राकृति श्रीवत्साङ्कितमात्रकौस्तुभमणिच्छायारुणं कारणं विश्वेषां तव रूपमैक्षत विदितस्ते विभो भातु मे कालाम्बोधकलाय कोमलरुचि चक्रेण चक्रं दिवसाम् आवृण्वानं मुदारमन्दहसितस्यन्धप्रसन्नाननम् राजत्कम्बुगदारि पङ्कजधर श्रीमद्भुजामण्डलं सस्तुष्टिकरं वपुस्तव विभो भद्रोकमुद्वासयेतु दृष्ट्वा सम्भ्रत सम्भ्रमः कमलपुस्तत्पादपादोरुहे वर्षावेशवसंवदो निपिततः प्रीत्याकृतार्धी ध्यानास्वेव मनीषतं मम विभो ज्ञानं तदा पादया दैत्य भवत्स्वरूप परमित्याचष्टतं त्वां भजे ताम्रे चरणे विम्रमदतं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्वविधिभिर्सम्बन्धोऽपि सञ्जायते इत्याभाषगिरिं प्रतोष नितरां चित्तस्तगूढस्वयं सृष्टौ तं समुदैरयः स भगवन् उल्लासयोल्लाघताम् इति श्रीमन्नारायणीये हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं चेति सप्तमं दशकं समाप्तं नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते एवं तावत् अधोऽधा अष्टमं दशकं प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनम् एवं तावत् प्राकृतपक्षयान्ते रामे कल्पे व्याधिमे लब्धजन्म ब्रह्म भूयस्तत्त्व एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानाम् एवं सोऽयं चतुर्युजय सहस्रमितान्यहानि तावन्मितास्य रजनी बहुशो निनाय निद्रास्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहुरसोस्ततोऽस्य रात्रिम् अस्मादृशं पुनरहर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्राह्मकल्पजनुषां परायुषान्तु सुप्तप्रबोधनसमास्ति तथापि सृष्टिः पञ्चाशदब्धमधुना स्वययोर्धरूपम् एकं पदार्थमिति वृच्छहिति तत् हि वर्ततेऽसौ तत्राञ्चरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्भिलासान् दिनावसाने दसरोजयोनिः सुषत्तिकामस्त्वयि सन्निलिन्ये जगन्ति च त्वज्जठरं समीयुः तदेदमेकार्णवमास विश्वम् तवैव वेशे पनिराजशेषे जलैकशेषे भुवनेश्वशेषे आनन्दसान्द्रानुभवस्वरूपः स योगनिद्रा परिमुद्रितात्मा शक्तिं प्रलयावसाने प्रबोधये त्वादिशताखिलादौ तया प्रसुप्तं परिसुप्तशक्तिं व्रजेन तत्राखिल जीवधाम्ना चतुर्युगाणां च सहस्रमेवं तयुक्तसुप्ते पुनरद्वितीये
कालाक्षशक्तिः प्रथमप्रबुद्धा प्रबोधये त्वां किल विश्वनाथ विबुध्य च त्वं जनगर्भसायिन् विलोक्य लोकान् अखिलान् प्रलीनान् देशेश सूक्ष्मात्मतया निजान्तः तिष्ठेषु विश्वेषु ददात दृष्टिम् ततस्मदीया दयिनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मम् निलीन निःशेष पदार्थमाला संक्षेमरूपं कुलायमानं तदेतदम्बोरुह कुड्मलन्ते बले कलेबरात्तोयपदे प्ररूढम् बहिर्निरीतं परितस्फुरद्भिः सदामभिध्वान्तमलन्यकुन्तत् सम्पुल्लपत्रे नितरां विचित्रे तस्मिन् भवद्वीर्यदुते सरोजे सपद्भजन्मा विधिराविरासीत् स्वयं प्रबुद्धा विखिलवेदराशिः अस्मिन् परात्मन् अनुपाद्मकल्पे त्वमित्त्वमुत्तापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धवातालयवास विष्णो इति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं नाम अष्टमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ नवमं दशकम् इतस्स कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्विदिदमम्बुधा उदितमित्यनालोकयन् तदीक्षण कुतूहलात् प्रतिदिशौ विवृत्ताननः चतुर्वदनता मगाद्विकसदष्टदुष्टम्बुजाम् महार्णव विघूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयं तव तनन्तु नालोकयन् कयेष कमलोदरे महति निस्सहायो ह्यहम् मम्बुजं समजिनीति चिन्तामगातु अमूल्य हि सरोरुह किमपि कारणं सम्भवेत् इति कृतनिश्चयस्य खलु नालरन्ध्राध्वना सयोगबलविद्यया समवरूढवान् प्रौढधीः तदीयमतिमोहनम् न तु कलेबरं दृष्टवान् ततस्त कलिनालिका विवरमार्गगो मार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे शिखनिषिन्न एकाग्रदी समाधिबलमाददे भवदनुग्रहैकाग्रही सतेन परिवत्सरैर्दृढसमाधिबन्धोल्लसत् प्रबोधविशदीकृतः स खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्ग्रसा प्रचष्ट परितुष्ट दीर्भुजगभोगभागाश्रयं किरीटमकुटोलसत्कटकहारकेयूरयुं मणिस्फुरितमेकलं सुपरिवीतपीताम्बरं पलायकुसुमप्रभं कलतलोलसत्कौस्तुभम् वपुस्तदयि भावये कमलजन्मने दर्शितं श्रुतिप्रकर दर्शित प्रचुर वैभव श्रीपते जय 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 हरे जय जय प्रभो पदमुपैषि दृष्टा दृशोः पुरुषदिशमासु मे भवन निर्मितौ कर्मटाम् इति स्तुहीनवर्णित सगुण महिमा पाहि माम् लभस्य भुवनत्रयी रचन दक्षतामक्षतां गृहाणमदनुग्रहं कुरु तपस्य भूयो विदे भवस्य किल साधनी मयि च भक्तिरच्युतटे कुर्तुतीर्यगिरिमाधदा मुदत चेतसं वेधसम् ततस्य कृततपास्ततस्य खलु दिव्यसंवत्सरान् अवाप्य च तपोबलं मतिबलं पूर्वाधिकम् उदीक्ष किल कम्पितं पयसि पङ्कजं वायुना भवद्बलविजृम्भितः पवनपादसीपीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह
प्रकल्प्य भुवनत्रयं प्रववृते प्रजानिर्मितौ तदा विदकृपाभरो मरुत्पुराधीश्वर तमासु परिपाहि मां गुरुदयोचितैरीक्षितैः इति श्रीमन्नारायणीये जगत्सृष्टिवर्णनं नाम नवम दशकं समाप्तं। नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते। अथ दशमं दशकं सृष्टिभेदवर्णनम् अथ दशमं दशकं सृष्टिवैविध्यवर्णनं वैकुण्ठवर्धितबलोदभवत्प्रसादात् अम्बोजयोनिरसृजत् किल जीवदेहान् स्नूनि दारु सास्नूनि भूर्हमयानि तदा तिरिश्चाम् जातिर्मनुष्यनिवहानपि देवभेदान् इत्याग्रहः श्रीमतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां ससृष्ट्वा उत्तामतामसपदार्थविधानदूनः तेने त्वदीयचरणस्मरणौ विशुद्ध्यैः तावत् सज्जमनसा सनकं सनन्दं भूयः सनातनमुनिं च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानाः तत्त्वादभक्तिरसिका जगृहुर्न वाणीं तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भूमज्जतो जनिमृडो भवदेकदेशः नामानि मे कुरु पदानि चहाविरिञ्चे त्याजौरुरोध किल तेन स रुद्रनामा एकादशाह्वयतया विभिन्नरूपं रुद्रं विदाय दयितात् वनिताश्च तद्वा तावञ्च दत्त च वदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरन्तं रुद्राभि सृष्टभयदा कृतिरुद्रसङ्गः सम्पूर्णमाणभुवनत्रयचीत भीतचेताः मामा प्रजासृज तपश्चर मङ्गलाये याचष्टतं कमलभूर्भवदीरितात्मा तस्या दश सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिरा क्रतुमुनिः पुलः पुलस्यः अङ्गादजायत मृगश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकान् विसृजन्नदकर्धमञ्च वाणीं विदाय विधिरङ्गजसङ्कुलो भूत् तद्बोधिकैस्तनक दक्षमुखैस्तनूजैः उद्बोधितस्य विररामतमो विमुञ्चन् वेदान् पुराणनिर्मानपि सर्वविद्याः कुर्वन् निजानन गणाश्चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससद्गवृद्धिम् अप्राप्नुवं तव पदाम्बुजमाश्रितो भूत् अनन्यो जानन्युपायमतदेह भजो विभज्य श्रीपुंसभावमभजन्मनु तत्त्वतुभ्यां ताभ्यां च मानुषकुलानि विवर्धयं स्वं गोविन्दमारुतपुरेश निरुन्धिरोगान् इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं नाम दशमं दशकं समाप्तं। नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते। अथ एकादशं दशकं सनकादीनां वैकुण्ठप्रवेशवर्णनं जय विजय सापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं च क्रमेण सर्गे परिवर्धमाने कदापि दिव्यासनकादयस्ते भवद्दिलोकाय विकुण्ठलोकं प्रपेदिरे मारुतमन्दिरेशा मनोजनैः श्रेयसकाननाद्यैः अनेकवापी मणिमन्दिरैश्च अनोपमन्तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्षाः
भवद्दिदृक्षून् भवनं विवृक्षून् दांसौ जयस्तान् विजयोऽप्यरुन्धाम् तेषां च चित्ते पदमापकूपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टो युवां दैत्यगतिं भजेतम् इति प्रसप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोऽस्ति नेमतुस्तान् तदा ज्ञाय भवानवाप्तः सहैव लक्ष्या बहिरम्बुजाक्षा खगेश्वरः समर्पितचारुबाहुः आनन्दयन् स्वां न विराममूर्त्या प्रसादगीर्भिः स्तुतो मुनीन्द्रान् अनन्यनाधावदकार्ष्यदौ संरम्भयोगेन भवे स्त्रीभिर्माम् उपेतमित्यात्तप्रपन्यगादीः तदीयवृत्त्या वदकाश्यपाक्तौ सुरारिवीरावृतौ द्वौ सञ्जासमुत्पादन कष्टचेष्टौ यमौ च लोकस्य यमाभिवान्यौ हिरण्यपूर्वपसिपकुलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नादमशेषलोकम् उषान्यरुन्धं निजवासनान्दौ हिरण्य तयो हिरण्याक्ष महासुरेन्द्रः प्रणाय धावन्ननवाप्तवैरी भवत्प्रियाक्ष्वां सलिले निमज्ञा चचार गर्वादिदनं गदावान् ततो जलेशात् संभवन्तं निशम्य बभ्राम गवेशयन् स्वां भक्तेकदृश्य कृपानिधे त्वं निरुन्धिरोगान्मरुदालये सा इति श्रीमन्नारायणीये एकादशं दशकं समाप्तम् अदि श्रीमन्नारायणीये सनकादीनां वैकुण्ठप्रवेशवर्णनं जय विजयशापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं चेति एकादशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते श्री अथ द्वादशं दशकं वराहावतारवर्णनं भूम्युद्धरणवर्णनं च स्वयंभुवो मनुरधो जनसर्गशीलः पृष्टा महीमसमये सलिले निमग्नां षष्ठारमापसरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सज्जलोके कष्टं प्रजा सृजति मय्यव निर्निमग्ना स्थानं सरोजवः कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्बोरुहक्षतनपादयुगं व्यचन्तीत् आहा विभो जलमहं न पिबं परुस्तात् अभ्यातिमज्जति मही किमहं करोमि इत्थं तदङ्घ्रियुगलं चरणं यतोऽस्या नासापुटात्मवसमः शिशुकोलरूपी अङ्गुष्ठमात्रवपुरुत्पतितः पुरस्तात् भूयोदकुम्भे सदृशः समजृम्भदास्त्वम् अभ्रे तदाविदमुदीक्ष भवन्तमुच्चैः विस्मेरितां विधिरगात् सहसूनुविश्वैः कोसावचिञ्च महिमा कुटिरुस्तुतो मे नासापुटात् किमु भवेदजितस्य माया चित्तं विचिन्तयति धातरिशैलमात्रः दद्वो सज्जो भवन् किल जगज्जितघोरघोरम् तन्ते निनादमुपकन्य जनस्तपस्ताः सत्यं स्थिताश्च मुनयो नूर्भवन्तं तत्रोत्र हर्हुलमनापनिर्जभूनः तोयासयं विपुलमूर्तिरवातरस्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोत्क्षिप्तवा
कालधिरवाङ्गघोरकोणः तूर्णप्रदीन जलदः पूर्णदक्षा स्तोत्रोन्मुनीन् शिरसयन्नवतेरि तत्त्वम् अन्तर्जलं तदनु सङ्कुलनक्रचक्रम् भ्राम्यत्तिमिङ्गिलकुलं पुरुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्तान् आकम्पयन् वसुमती गवेशयस्त्वम् दृष्ट्वा ददैश्च हतकेन रसातलां ते संवेशितां झटिति कूटपितिर्विभो त्वम् आपातु कान विगणय्य सुरारिखेटान् दंशाकुरेण वसुधा सलीलम् अभ्युद्धरन्न दधरां दशनाग्रलग्नम् मुष्टाङ्कुराङ्कितयुवादिकपीवरात्मा उद्धूतघोरसलिलाजलतेरुदञ्चन् क्रीडावराहवपुरीश्वर पाहि रोगात् इति श्री अन्नारायणीये वराहावतारवर्णनं भूम्युद्धरणवर्णनं चेति द्वादशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अधा त्रयोदशं दशकम् जन्याक्षं तावद्वरद भवदन्वेषणपरं चरन्तं सावर्ते पयसि निजजङ्घा परिमिते भवद्भक्तो गत्वा कपटुदीर्नारदमुनिः शनैरुचे नन्दन् तनुजमपि निन्दस्तव बलं समायावी विष्णुर्हरति भवदीयां वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः तदन्क्वासौ क्वासाविति समुनिना दर्शतपतः भवन्तं साम्प्रापद्धरिणिधर मुत्यन्तमुदकात् अहो हारण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विञ्जन्तम् इति सुतमवज्ञाय भगवन् महीन्द्रुष्टा दंष्टा चरितचक्तां सेन महसा पयोधावादाय सबमुदयुक्तामृतविधौ गणापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदः नियुद्धेयन् निरुद्येन क्रीडन् घटघटरवोत्कृष्टवियता प्रणालोको सुप्यान् मिलति सुरसङ्गे धृतममं निरुञ्जा सञ्जातः प्रथममिति धात्रा जगदिशे गदोन्मध्ये तस्मिन् स्तव खलु गदायां दितिभुवः गदाघातौ भूमौ झटिति पतितायामहवो मुदस्सेरा तस्यं धनुजकुलनिर्मूलनचनं महाचक्रं श्रुत्वा करभुवि ददानोरुचिषे ततः शूलं कालप्रतिमरुषि दैत्यैर्सृजति तयित्यन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्वा सकलो विद्युतं सबतनोत् गलन्माये मायास्त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कलनवनिपातेन विदुते ततो मायाचक्रे विततघनरोषान्धमनसं गरिष्ठाभिर्मुष्टिप्रवृतेभिरभिघ्नन्तमसुरं सदा सपादाङ्गुष्ठेन श्रवणपदमूले निरवधिः महाकायः सोऽयं तव चरणपातप्रमिततः गलद्गतो व्यक्ता दपददृशिभिः श्लाघितहतिः तदा त्वामुत्तामप्रथमभरविज्योतिहृदयाः मुनीन्द्रा श्रुतिभिरनुवन्नध्वरतनुम् स्वचिच्चन्दो रोमस्वपि गुण कुसगणच्छुषि घृतं चतुर्होतारुग्रं सृगपि वदने चोदरयिडा
ग्रहाजिह्वायां ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यं देशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखैरैर्योमुदितमनाः महीयश्वा मूर्त्या विमलतरकीर्त्या च विलसन् तदिष्टं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणे हिरण्याक्षवदवर्णनं नाम त्रयोदशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं चतुर्दशं दशकम् समनुसृततावकाङ्घ्रियुग्मः समनुस्पङ्कजसम्भवाङ्गजन्म निजमन्तरमन्तरायहीनं चरितं ते कथयन् सुखन्निनाय समये खलु तत्र कर्धमाख्यः गृह्णीच्छाय भवत्सदीयवाचा द्रुतसर्गरसो निसर्गरम्यं भगवं सामयुतं समास्य शिशेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजिपाणिपद्मम् हस्तोल्लसिताननौ विभोत्वं पपुराविष्कुरुषे स्म कर्धमाया स्तुवते कुलकाय वृताय तस्मै मनुपुत्रीं दयितां न वापि पुत्रीं कपिलं च सुतं समेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनस्सतरूपाय महिष्या गुणवत्या सुताया च देवहूत्या भवधीरतनारदोपतिष्ठः समगात्कर्दममागति प्रतीक्षम् अनुपोमवृतं च देवहूतिं तरुणीरत्रमवाप्य कर्धमोऽसौ भवदच्च निरीतोऽपि कान्तस्यां दृढशुश्रूषणया ददौ प्रसादं पुनरस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने हिताकुलसङ्कुलो नवात्मा व्यवहरद्देवपदेषु देवहूत्या शतवर्षमदव्यतीतसोऽयं तव कन्या समवाप्य धन्यरूपाः वनयानसमुच्यतोऽपि कान्ता हितकृतजननो सुकोऽन्यवासीत् निजभर्तुगिरा भवन्निसेवा नियताया मददेव देवहूत्या कपिलस्त्वमचा यथा जनानां प्रदयिष्यन् परमात्मतत्त्वविद्याम् वनमेयुषि कर्दमे प्रसन्ने मनसर्वस्वमुपादिशन् जनन्यैः कपिलात्मकवायुमन्दिरेशा त्वरितं त्वं परिपाहि मां गदौघात् इति श्रीमन्नारायणीये कपिलोपाख्यानं नाम चतुर्दशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्री पञ्चदशं दशकम् अथ कपिलोपदेशं पञ्चदशं दशकं समाप्तम् अथ पञ्चदशं दशकं कपिलोपदेशम् अतिरिहगुणसक्ता बन्धकृतेश सक्ता समत कुतुपरुन्धे भक्तयोगिस्तु शक्तिं महदनुगमलभ्या भक्तिरेवाच्य साध्या कपिलतनुरित्यत्वं देवभूत्यैन्यगादि प्रकृतिमहदहङ्काराश्च मात्राश्च भूतान्यपि हृदपि दसाक्षी पुरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्या कपिलतनुरित्यत्वं देवभूत्यैन्यगादिः प्रत्यगुणगणौघे राज्ञने राज्यते पूरुषोऽयं यदि तु
यदि तु सजति तस्यां तर्गुणास्तं भजेरन् मदनु भजन सत्त्वालोचने पार्श्वपे साप्यपेयात् कपिलतनुरित्यत्वं देवभूत्यैन्यगादि बलमतिरुपात्तेन रासनाध्येर्मदङ्गं गरुडसमधिरूढं दिव्यभूषायुधाङ्कं तुरिततमालं शीलयेतानुवेलं कपिलतनुरितित्वं देवभूत्यैन्यगादि मम गुणगणलीला कर्णनेन कीर्तनाद्यैः यमसुरसरिदोघा प्रख्यचित्तानुवृत्तिः भवते परमभक्ते साहि मुक्तोर्विजेत्री कपिलतनुरितित्वं देवभूत्यैन्यगादि बहुलहिंसा सञ्चितार्थै कुटुम्बं प्रतिदिनमनुपुष्पन् श्रीतेजो बाललारी विसति हि गृहसक्तो यातनां मय्य भक्तः कपिलतनुरितित्वं देवभूत्यैन्यगादिः युवति जठर खिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधा पीडयुल्लङ्घ्य बाल्यं पुनरपि बतमुष्या मुह्यातेव तारुण्यकाले कपिलतनुरितित्वं देवभूत्यैन्यगादिः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाद्वोपगामी मयि निहितमकामं कर्मदूतप्रदार्थं कपिलतनुरितित्वं देवभूत्यैन्यगादिः इति सुविदितविवेद्यां देवहे देवभूतिं कृतिनुतिमनुगुह्या मनु कृतनुतिमनुगृह्य त्वं गतो योगिसङ्गैः विमलमतिरतासो भक्तियोगेन मुक्ता त्वमतिजनहितार्थं वर्तते प्रागुदीत्यां परमकिमुमुहुक्त्या त्वदाम्बोजभक्तिं सकलभयविनेत्रं सर्वकामोपनेत्रीं वदसि खलु दृढत्वं त्वय्यदूयामयान्मे गुरुपवनपुरे सा त्वय्युपादस्त्वभक्तिं स्वभक्तिम् इति श्रीमन्नारायणीये कपिलोपदेशन्नाम पञ्चदशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अदा षोडशं दशकं नरनारायणावतारवर्णनं दक्षयागवर्णनं च दक्षो विरिञ्चतनयोदमनोस्तनूजां लब्धा प्रसूतिमिह षोडशशापकन्याः जन्मे त्रयोदश ददौ पितृषु सदां च स्वहं हविर्भुजि सतीं गिरिशे त्वदंसे मूर्तिर्ह्यधर्मगृहिणी शुशुवे भवन्तं नारायणं नरसकं महितानुभावं यज्जन्मनि प्रमिदिताः कृततूर्यघोषाः तत्पुष्कोत्करान् ववृषन्नुनुः सुरौकाः दैत्यसहस्रकवचं कवचैः परीतं सहस्रवत्सरतपःसमराभिलव्यैः पर्याय निर्मिततपःसमरो भवन्तौ शिष्टैककुङ्कटममुं न्यहतां सलीलम् अन्याचरन्नुपति सन्नपि मोक्षधर्मं सम्भ्रातृमान् सबरिकाश्रममध्यवासी सक्रोधते शमतपोबलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिगायमारम् कामो वसन्तमलयानिलबन्धुसारी कान्ता कटाक्षविषकैर्विकसिद्विलासैः विद्यन्मुहुर्मुहुर कम्पमुदीक्ष च त्वां भीतस्त्वयाध जगदे मृदुहासबाजा वीचालमङ्गज वसन्तसुराङ्गिनावः मन्वासनम् इह जुषुत्वमिति ब्रुवाणः त्वं
तौ विस्मयेन परितः सुवस्तामधैषां प्रादर्शय सपरिचारककातराक्षीः सम्मोहनाय मिलता मदनादयस्ते तद्वापि कापरिमलै विलमोपमापुः दत्तां त्वया च जगर्हुस्तवयैव सर्वीः सर्वासिराङ्गगर्व शमने पुनरुर्वसीन्ताम् दृष्टोर्वसीं तव कदां च निशम्य शक्र पर्याकुलो जनिभवन् महिमाममर्षात् एवं प्रशान्तरमणीय तव तरावतारात् तत्तो त्वत्वोऽधिको वरदतु कृष्ण तनुस्त्वमेव दक्षसुधातरितिला दक्षु दक्षस्तुधातुरतिलालनया रजोन्दः नात्यादृतस्त्वयि च कष्टमसान्तरासीत् येन व्यरुन्ध भव येनु व्यरुन्ध सबवत्तनुमेव सर्वम् यज्ञे च वैरपि सुने स्वसुतं यमानेत् कुद्धे समर्जितमुखः स तु कृतशेषः देवप्रसादितः राधतलब्धजीवः तत्पूरि क्रतुवरः पुनरापशान्तिं सत्वं प्रशान्ति करपाहि मरुत्पुरेशा इति इति श्रीमन्नारायणीये नरनारायणावतारवर्णनं दक्षयागवर्णनं चेति षोडशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अदा सप्तदशं दशकं ध्रुवचरितवर्णनम् उत्तानपादनृपतेन वननन्दुनस्या जाया बभूव सुरुचिरुहतरामभीष्टा अन्या सुनीतरतिभट्टुरनाधृता सा त्वामेव नित्यमगति शरणं गताभूत् अङ्के पितुः सुरुचिपुत्रिकमत्तमन्तं दृष्ट्वा ध्रुव किल दृष्ट्वा द्रुह किल सुनीतसुतोधिरोक्षन् आचिक्षिपे किल शिशु सुतरां सुरुच्या दुस्सं च जा खलु भवद्विमुखैरसूयाम् तन्मोहिते पितरि पश्यति दारवस्ये दूरं दुरक्तिनित निहितः सगतो निजाम्बाम् सापि स्वकर्मगतिः सन्तरणाय पुंसां तत्पादमेव शरणं शिशुवेव सशंसा आकर्णसोऽभ्यभवदच्च निश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्टनारदनिवेदितमन्त्रमार्गः त्वामारराध तपसा मधुकाननान्ते ताते विषण्णवृदेन करीं गतेन श्रीनारदेन परिशान्तितचित्तवृत्तौ बालस्त्वतर्पितमना क्रतुवर्धितेन नित्ये कठोरतपसा किल पञ्चमासान् तावत्तपोबल निरुच्छ्वसिते दिगन्ते देवार्दितस्त्वमुदयकरुणार्धचेता मुदयत्करुणाद्यचेताः तद्रूपचित्र सनिलीनमुमते पुरस्तात् आविर्बभूविद विभो गरुडाधिरूढः तद्दर्शन प्रमद भारत रङ्गितन्तम्
दिग्भ्रां दृग्भ्यां निमग्नमिव रूपरसायने ते तुष्टु शर्माणमवगम्य कपोलदेशे संसृष्टवानसि दरेण तदादरेण तावद्विबोधविमलं प्रणुवन्तमेनम् आभाषथास्त्वमगम्य तदीयभावम् राज्यं चिरं समानुभूय भुजस्व भूयः सद्वोत्तरं ध्रुवपदम् विनिवृत्तिहीनम् इत्यूचिषित्वयि गते नुक्रन्दनोऽसौ आनन्दता किल जनो नगरीमुपेतः रेमे चिरं भवदनुग्रह पूर्णकामः ताते गते च वनं माधृतराज्यभारम् यक्षेण देवनिहते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनुज्ञः स्यां च प्रसन्न हृदयाद्धनदादुपेतात् तद्भक्तिमेव सुदृढामवृणोन्महात्मा अन्ते भवत्पुरुषनीतिविमानयातः अन्ते पुरुषनीतिविमानयातः तत्र समं ध्रुवपदे मुदितो यमास्ते एवं समुच्चलपालनलोलदेस्त्वं पातालयाधिपनिरुन्धममामयोगान् इति श्रीमन्नारायणीये ध्रुवचरितवर्णनं नाम सप्तमं दशकं समाप्तम् सप्तदशं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अतः अष्टादशं दशकं जातस्य ध्रुवकुल एव तुङ्गकी अष्टादशं दशकं ऋतुचरितवर्णनं जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनीसुतः समवेन नाम तद्वोदिषद्यदितमतिः स राजवर्यः तत्पादे निहितमनावनङ्गतो भूत् पापोऽपीक्षिततलपालनाय वेनः पौराद्यैरुपनिहित कठोरवीर्यः सौरे सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययौच्छीस्तु सम्प्राप्ते हितकदनाय तापसौगे मस्तोऽन्यो भुवनमतिर्न कश्चनेति तन्ना तन्निन्दावचनपरो मुनीश्वरैस्तः तन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्रो सुलभदशा मनाहि वेनः अन्नासात् फलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे तत्यागे परिमितता ददौरुदण्डात् दुर्दण्डे परिमितते त्वमाविरासीः विख्यातपुदुरिति तापसोपदिष्टैः सूताद्यै परिणुतभावि भूरिवीर्यः पेनार्ता कबलितसम्पदं धरित्रीन् आक्रान्तं निज धनुषा समावकाशीः भूयस्तां निजकुलमुख्यवर्तवस्य युक्तैः देवाद्यैः समुचितचारुभाजनेषु अन्नादीन्यभिलषतानि यानि तानि सच्चन्दं सुरभितसूनु दूदुहस्त्वम् आत्मानं यजति मुखैस्त्वयि त्रिधामन् आरब्धे सततमवादिमेधयागे शब्दालुशतमुख एतनीच वेषः श्रुत्वा स्वं श्रुत्वा स्वं तव तनयात् पराजितो भूत् देवेन्द्रं मुहुरितिर्वाजिनं हरन्तं पन्हो त्वं मुनिवरमण्डले जुषुहौ
जुहूषौ तुन्दाने कमलभवे क्रतो समाप्तै क्रतो समाप्तौ साक्षात् साक्षात् त्वं मधुरिपु मैक्षता स्वयं स्वं तद्दत्तं वरमुपलभ्य मुक्तिमेकां गङ्गां कदापि देवा शस्त्रस्तं मुनिनिवहं हितानि वसंसन् ऐक्लिष्टाम् ऐक्लिष्टाः सनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुबोधितं दधानः सात्मानं स्वयमगमो वसन्तसेवी तत्तादृक् वपुरीश सत्वरं मे रोगोगं प्रशमय पातगेहवासिन् इति श्रीमन्नारायणीये पुदुचरितवर्णनं नाम अष्टादशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्ना अथ एकोनविंशं दशकं प्राचेतसकथानुवर्णनं तदोस्तु दत्ता बुद्धिधर्मकर्मठः प्राचीनबर्हिर्भूतौ शतधृतौ प्रचेतसो नाम सुचेतससुतान् अजीजनत् तत्कुरुणाङ्कुरानि वा पितुस्तुतिच्छा तस्य शासनात् भवत्तपस्याभि भवत्तपस्याभिरता दशापि ते पयोनिधं पश्चिममेच्छ तत्तटे सरोवरं सन्ददृशुर्मनोहरं तदा भवत्तीर्थमिदं समागतः भवो भवत्सेव वकदर्शनादृतं प्रकाशमासाद्य पुरप्रचेतसाम् उपादिशत् भक्तसमस्तवस्तवं तत्स्तव स्तवं जम्प जपं जपस्ततमी जल स्तवं जपन्तस्तमी जलान्तरे भवन्तमासे विषया विशतायुतं समाः भवत्सु भवत्सुखा बहुसुखा सादरसादमीश्रयान् बभूवलोका ध्रुवन्न शीघ्रता ततो बिरेशा मतिमात्रवर्तिभिः स यज्ञहिंसा निरतोऽपि भावितः पितापि तेषां गृहयातना नारद प्रदर्शितात्मा भवतात्मतां ययौ कृपाबलेन व्यपुरं प्रचेतसाम् प्रकाशमाघः पतगेन्द्रवाहनः विराजचक्रादिवरायुतांशुभिः भुजाभिरष्टाभिरुदञ्चिदात् तद्युतिः प्रचेतसं तावदया च तामपि तमेव कारुण्यभरद्वराधनाः भवद्विचिन्तापि शिवाय देहिनां भवत्सवो रुद्रमतिश्च कामदा अवाप्य कान्तं तय तनयां महीरुहां तया तया रमध्वं दशलक्षवत्सरीं सुतोस्तु दक्षो न तत्क्षणाच्च मां प्रयास्यदेति न्यगतो मुदैवतान् ततश्च ते भूतलरोदिनप्तरून् कृता दहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तं तनयामवाप्यताम् दतुक्तकालं सुखिनो मिरे मिरे अवाप्य दक्षं च सुतं च सुतं कृताध्वरा प्रचेतसो नारदलब्ध्या धिया पुरानन्दपदं तदा विदः तमीसवातालयनाद पाहि माम् इति श्रीमन्नारायणीये प्राचेतसकथानुवर्णनं नाम
एकोनविंशं दशकं समाप्तं। नारायणाखिलगुरो भगवन् नमस्ते। नारायणाखिलगुरो भगवन् नमस्ते। अथ विंशतितमं दशकं। प्रियव्रतस्य प्रियपुत्रभूताद् अङ्गी अग्निद्रराजादितो हि नाभिः तां दृष्टवानिष्टदमिष्टि मध्ये तवैव तुष्टैर्भूतयज्ञकर्मा अभीष्टुतस्तत्र मुनीश्वरैस्त्वं यज्ञस्वतुल्यं सुतमध्यमानः स्वयं जनिष्येऽहमिति ब्रुवाणः तिरो ददा बर्हिषि विश्वमूर्ते नाभिप्रियाया मधमेरुमे देव्यां तवं सतो भूर्षभाभिधानः अलोकसामान्यगुणप्रभाव प्रभाविता शेषजडप्रमोदः त्वयि त्रिलोकी बुतिराच्छभारं निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवी गतं किलानन्दपदं पदन्ते इन्द्रस्त्वदुत्कर्षकृतादमर्षात् स्ववर्षनास्मिन् जनाभवर्षे यदा तदा त्वं निजयोगशक्त्या सवर् सवर्षमेत्न यददा सुवर्षं जितेन्द्रदत्तां कमनीं जयन्तीम् अदोद्वहन्ना त्वरता सयोऽपि अजीजनस्तत्र शतं तनूजान् येषां क्षितीशो भरतोऽग्रजन्मा न वा भवन् योगिपरा न वान्ये त्वपालयन् भारतवर्षखण्डान् सैकात्वसीतिस्तव शेषपुत्राः तपोबलात् भूसरभूयमीयुः उक्ता सुतेभ्योऽथ मुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गः मार्गम् स्वयं गतः पारमहंसवृत्तिम् अधा जडोन्मत्तपिशाचर्याम् परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचारकृत्स्नां महीमहीनात्मरसाभिलीनः स योगतं गोमुखकाकचर्यां चिरं चरन्नाप्यपरं स्वरूपं दवाहृताङ्गः कुटकाचले त्वं तापान् ममापा कुर्वातनाथा इति श्रीमन्नारायणीये वृषभयोगीश्वरचरितवर्णनं नाम विंशतितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ श्रीमन्नार अथ एकविंशतितमं दशकं जम्बूद्वीप दीपादिषु भगवदुपासना प्रकारवर्णनं नाम वर्णनम् मज्जोद्भवे भुव इलावृतनाम्नि वर्षे गौरी प्रधानजनिता जनमात्र भाजी सर्वेण मन्त्रनुतिभिः समुपास्यमानं सङ्कर्षणात्मकमधीश्वर संशये त्वाम् भद्राश्वनामक इलावृतना भद्राश्वनामक इलावृतपूर्ववर्षे भद्रश्रवो ऋषिभिः परिणूयमानम् कल्पान्तगूढनिगमोद्धरणप्रवीणं ध्यायामि देव हरशेषतनुं भवन्तम् ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यम प्रह्लादमुख्यपुरुषैः
परिसेव्यमाणम् उत्तङ्गशान्तधवलाकृतिमेधशुद्ध ज्ञानप्रदं नरहरिम् भगवन् भवन्तं वर्षे प्रतीचिललितात्मनिकेतुमाले नीलाविशेषललितस्मितशोभनाङ्गम् लक्षा प्रजापतिसुतैश्च निषेव्यमाणम् तस्याप्याय दुतकामतनुं भजे त्वाम् सम्ये उदीचि खलु रम्यकनाम्नि वर्षे तद्वर्षनादमनुवर्य सपर्यमाणम् भक्तैकवत्सरममत्सरवृषुभान्तम् अस्याकृतिं भवननाद भजे भवन्तम् वर्षं हिरण्मयमहाव्यहमौत्तराहम् आसीनमद्रिदुतिकर्मठकामठाङ्गम् संसेवतो पृथुगणप्रवरोर्यमायम् तं त्वां भजामि भगवन् परिचिन्मयात्मन् किञ्चोत्तरेषु कुरुषु प्रियाधरण्या संसेवितो महितमन्त्रनुतिप्रभेदैः तं शाङ्ग्रगृष्टघनपृष्ठगरिष्ठवर्ष्मा तं पाहि विज्ञनुतयज्ञवराहमूर्ते यां यां दिशं भजति कुरु किं पुरशाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णो श्रीनारदेन सह भारतखण्डमुख्यैः तं साङ्ख्ययोगनुतिभिः समुपास्यमानः आकल्पकालमिह साधुजनाभिरक्षी नारायणो नरसकः परिपाहि भूमन् प्राच्येर्करूपमयि साल्पल इन्दुरूपं द्वीपे भजन्ति कुशनामनिरूपम् त्वं चेम्बुरूपमदवायुमयं च साभे त्वं ब्रह्मरूपमयि पुष्करनाम्नि लोकाः सर्वे सर्वैर्वादिभिरुडुप्रकरैर्ग्रहैश्च पुच्छादिकेशवयवेशविकल्प्यमानैः तं सिंसुमारवपुषा महतामुपास्यः सन्ध्यासुरुन्दिनरकं सिन्धुसायिन् पातालमूलभविशेषतनुं भवन्तं लोकैककुण्डलविराजिसहस्रशीर्षं नीलाम्बरं नीलाम्बरं दुतहलं भुजगाङ्गनाभिः दृष्टं भजे हरगदान् गुरुगेहनाथा इति श्रीमन्नारायणीये जम्बूद्वीपादशु भगवदुपासना प्रकारवर्णनं नाम एकविंशतितमं दशकं समाप्तं नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते अथ द्वाविंशतितमं दशकम् अजामिलोपाख्यानम् अजामिलो नाम महीसुरपुरा चरन् विभो धर्मपथान् गृहाश्रमी गुरोर्गिरा काननमेच्च दुष्टवान् सदृष्टशीलां कुलटां मदाकुलाम् सतप्रशान्तोऽपि तथा हुताशयः सधर्मदुःसुज्य तया समारमन् अधर्मकारी दस्मी भवन् पुनः ततो भवन्नाम युते सुते रतिं समृच्य काले यमराज किङ्करान् भयङ्करां स्त्रीनभिलक्षयन् भिया पुरामनाक् स्मृतिवासना बलात् दुहावनारायण नामकं सुतं दुराशयस्यापि तदा त्वनिर्गतत् तदीयनामाक्षरमात्रमयि भवात् पुरोहि
पुरोभिपेतुर्भवदीय पार्षदाः चतुर्भुजाः प्रीतपटा मनोरमा माः अमुञ्च सम्पात्य विकर्षतो भटान् विमुञ्चतेत्यारुरुधुर्बलादमे निवारितास्ते च भवस्तनैस्तदा नैस्तदा तदीयपापं न किल न्यवेदयन् भवन्तु पापानि कथन्तु निष्कृते कुतोऽपि कुतोऽपि बन्धोन् कुतोऽपि भूदण्डनमस्ति पण्डिताः न निष्कृतिं किं विदिता भवादृशाम् इति प्रभो तत्पुरुषा बभाषिरे श्रुतिस्मृतिभ्यां विहिता व्रतादयः पुनन्ति पापं न लुनन्ति वासनाम् अनन्तसेवा तु निकृन्ततिद्वयीम् इति प्रभो तत्पुरुषा बभाषिरे अनेन भो जन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यत् गृहीन्नाम भयाकुलो हरेः इति प्रभो तत्पुरुषा बभाषिरे नृणाम बुद्ध्यापि मुकुन्दकीर्तनम् दहत्य गौखान् महिमास्य तादृशः यदाग्निरेषान्ति यदौषधं गतान् इति प्रभो तत्पुरुषा बभाषिरे इति इति ऋतैर्याम्यव इति तैर्याम्य भटैरपाश्रुते भवद्भटानां च गणेति रोहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्राप्ति भवत्पटैरसौ भवद्भटैः स किङ्किरावेदन संकितो यमः तदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयवृत्त्या न शिशिक्षदुत्सकैः सदेव वातालयनाद पाहि माम् श्री इति श्रीमन्नारायणीये अजामिलोपाख्यानं नाम द्वाविंशतितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ त्रयोविंशतितमं दशकं दक्षचरितं चित्रकेतूपाख्यानं च प्राचेततस्तु भगवन्नवप नवप प्राचेततस्तु भगवन्नपरो हि दक्षः तत्से तत्सेवनं यदि तव सर्गविवृत्तिकामः तत्सेवन अतसेवनं यदि तव सर्गविवृत्तिकामः आविर्बभूविद तदा लसदष्टबाहुः तस्मै वरं ददित तां च वधूमशग्नीम् तस्यात्मद्यास्त्वयतमी पुनः सहस्रम् श्रीनारदस्य वचसा तवमर्गमापुः नैकत्र वासमृषये सममोच शापम् भक्तोस्तमस्त्वऋषिरनुग्रहमेव मेने दृष्टा ततो दुहितुभिः सृजतः सुरौघान् दौहित्रसूरत तस्य विश्वरूपः तस्सूत्रवन्मितमजापयदिन्द्रमाजो देवत्वदीयमहिमा खलु सत्र सर्वचैत्रः प्राकूशसे प्राक्सूरसेन विषये किल चित्रकेतुः पुत्राग्रहे नृपतिरङ्गिरसः प्रभावात् लब्धैकपुत्रमद तत्र हते सपत्नी सङ्गैरमुह्यदवशस्तव माययासौ तस्मास्मिपुत्र इति तस्य गिरा विमोहं त्यक्त्या त्वदर्चनविधौ नृपतिञ्चियुङ्क्ता नृपतिन्ययुङ्क्ता श्रोत्रं च मन्त्रमपि नारदतो दलब्ध्वा तोयाशेषवपुषो ननु ते तपस्यन्
विद्याधराधिपतितां सहि सप्तरात्रे लब्धाप्यकुण्ठमतिरन्व भजद्भवन्तं तस्मै मृणालधनलेन सहस्रचेष्टा रूपेण बद्धनुति सिद्धगणावृतेन प्रादुर्भवन्न चिरतो नुतिभित्तसन्नः तत्त्वात्मतत्त्वमुग मनुगृह तिरोधदाता तद्भक्तमोनिरदक्षोपे च लक्ष्यलक्ष्यं वर्ष्मा वर्षाणि अरुकुलमना भुवनेषु कामं सङ्गापयन् गुणगणं तव सुन्दरीभिः सङ्गातिरेकरहितो ललितं चचार अत्यन्तसङ्गविलयालभवत्प्रणुन्नः नूनं सरूप्य गिरिमाप्य महः समाजे निःसङ्कमङ्ककृतवल्लभमङ्गजारिं शङ्करं परिहसन् मयाभिषेपे निःसम्भ्रमस्त्वमयाचितशापमोक्षः इत्तासुरत्वमुपगम्य सुरेन्द्रयोधी भक्तात् भक्तात्मतत्त्वकथनैः समरे विचित्रं शत्रुरपि भ्रममवाप्य गतं पदन्ते तस्येवनेन दितिरन्ध्रवदोत्ततापि तन्प्रास्तुते तन्प्रास्तुतेन्द्रवसुधो मरुतोऽभिलेभे दुष्टाशयेऽपि सुभदैव भवन्निसेवा दत्तादृशत्वमवमां भवनालयेशा इति श्रीमन्नारायणीये दक्षचरितं चित्रकेतूपाख्यानं चेति त्रयोविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते